रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायापतये नमः। बुद्धिर्बलं यशोधैर्यं निर्भयत्वं मनोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। प्रथमो हनुमन्नाम द्वितीयो भीम एव च पूर्णप्रज्ञतृतीयस्तु भगवत्कार्यसाधका ब्रह्मान्ता गुरुवः साक्षात् दिष्टं देवं श्रियप्रति आचार्या श्रीमदाचार्या सन्तु मे जन्म जन्मनि। चन्द्रविभूषण चन्द्रपुरोर्गैवल्यपदाम्बुजं पवमानम् आनन्दतीर्थमहामुनिराजं गोविन्दभट्टशिखामणिमीड् प्राणगणाधिपतिं भुवि वाणि प्राणसमं दयया हवकीलम् आनन्दतीर्थमहामुनिराजं गोविन्दभट्टशिखामणिमीड् श्रीहनुमन्तमनन्तभुजिष्यं लङ्घितसिन्धुमुरस्तमनीन्द्रम् आनन्दतीर्थमहामुनिराजं गोविन्दभट्टशिखामणिमीड् भीषणदुष्टकुलान्तकवीमं भीममवीतिदमिष्टजनान् आनन्दतीर्थमहामुनिराजं गोविन्दभट्टशिखामणिमीड् शान्तमनन्तनिशान्तसमावय शान्तकुलेककुलेकिलजातम् आनन्दतीर्थमहामुनिराजं गोविन्दभट्टशिखामणिमीड्। धन्यवादः।